विशन्तु मे देव सदा त्वदीया दया तरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्ति सरस्वती संश्रितकामधेनुम्। श्री गुरुभ्यो नमः। वंदे संस्कृतमातरम्। नमः सर्वेभ्यः। शुभ सायम्। इदानीं स्वप्नवासवदत्त नाटकम् आरभते। नान्द्यन्ते पुनरेकवारं किञ्चित् तत्र उक्त्वा अनन्तरम् अग्रे गच्छामः। नान्द्यन्ते ततः प्रविशति सूत्रधारः। नान्दीति पूर्वरङ्गस्य अन्तिमः भागः। तद् कृत्वा तद् अनन्तरं तत्र इदानीं नाटकप्रदर्शनं यदा गच्छन्ति तदा घण्टानादः भवति। कदाचित् 3 वारं कुर्वन्ति, कदाचित् 5 वारं नेपथ्ये द ग्रीन् रूम् सर्वे विधयः भवन्ति। तदनन्तरं सूत्रधारः रङ्गमञ्चं प्रविशति। अत्र सः आगच्छति। सूत्रधारः आगत्य एतत् पद्यं वदति। उदय नवेन्दु सवर्णा वासवदत्तावलौ बलस्य त्वां पद्मावतीर्णपूर्णौ वसन्तकम्रौ भुजौ पाताम्. As I told, this combines, this has the characters, all the major characters of this drama: Udayana, Vasavadatta, Padmavati, and Vasantaka. And this type of there is a beauty in this. It is called as Mudra Alankara. In Muthuswami Dikshitar Kritis, Bhavantah Prayaha Ragasya Nama Bhavati Tatra Mudra, Raga Mudra Bhavati. ततः कवेः चमत्कारः। अत्र सः नाटकस्य प्रमुखपात्राणां परिचयम् अत्र सूत्रधारस्य पद्यद्वारा कारयितुम् इच्छति। अत्र पुनः यत्र सन्धिः अस्ति तद् पदच्छेदं कृत्वा पठामि। उदय नवेन्दु इति एकपदमेव। उदय नवेन्दु सवर्णौ, अत्र आसवदत्ताबलौ, तत्र सन्धिः अस्ति। उदय नवेन्दु सवर्णौ आसवदत्ताबलौ बलस्य त्वां पद्मावतीर्णपूर्णौ वसन्तकम्रौ भुजौ पाताम्. बलस्य भुजौ त्वां पाताम्. That is the main gist of this poem. May the strong arms of Balarama protect you. तत्र सामाजिकाः सन्ति, आगताः सन्ति सर्वे नाटकं द्रष्टुं। तत्र अन्यदेकम् अस्ति। तत्र एकः अर्थः तु बलरामस्य भुजौ इति। उदय नवेन्दु इत्युक्ते न शुक्लपक्षे यदा इन्दोः उदयः भवति, नवेन्दु तत्र प्रकाशमानौ। अनन्तरम् आसव इत्युक्ते मद्यम्, आसवदत्ताबलौ मद्यपानेन शिथिलितौ अथवा अलसौ। पद्मावतीर्ण पूर्णौ इत्युक्ते कमलम् इव कोमलौ। वसन्तकम्रौ वसन्तमास इव मनोहरौ बलस्य भुजौ पाताम्. तत्र अन्य अर्थः इत्युक्ते we can just अत्र उदयनस्य वासवदत्तायाः च कथमस्ति स्थितिः? ते अबलाः, अबलौ. Udayana has lost his kingdom. Vasavadatta is in disguise. बलस्य भुजौ इत्युक्ते तस्य मन्त्रिणौ योगन्धरायणः रुमण्वान्. अतः अनन्तरं पद्मावतीर्णपूर्णौ इत्यत्र पद्मावती इति राजकुमार्या द्वारा तत् मनोरथ पूर्णं भवति. वसन्तकम्रौ, just as the spring they unite in the start of the spring. वसन्तमासे यथा प्रेमिणां मिलनं भवति तथा तादृशमपि अर्थम्. एवमेव संस्कृतपद्यानां वैशिष्ट्यम् इदमस्ति.
अस्माकं योग्यतानुगुणम् एवमपि भवति इति वक्तुं शक्नुमः। अस्तु, अत्र एवमेव मुख्यतया तत्र वस्तुनिर्देश नान्दीपद्ये एवं भवति। नमस्कारः भवेत्, वस्तुनिर्देशः भवेत्, भिन्नभिन्नलक्षणम् अस्ति तत्र नान्दीपद्ये एवं भवेत् इति, अथवा प्रथमश्लोके अत्र नाटकस्य पात्राणां परिचयः श्लोकद्वारा भवति। अत्र आर्या इति छन्दः, दिस् इस् अ मात्रा छन्दस्। 12-18 इति मात्रा, लघु गुरु मात्रा तत् यदा भवति तथा ह्रस्वदीर्घयोः तत् सर्वम् अधिकं तत्र न वदामि, केवलं नाम वदामि। अस्तु, सः एतद् उक्त्वा एवम् आर्यमिश्रान् विज्ञापयामि। आर्यमिश्रः इत्युक्ते सामाजिकाः ये नाटकं द्रष्टुम् आगताः, तेषु निवेदयामि, विज्ञापयामि। सः तथा वदति, नेपथ्ये किमपि ध्वनिः श्रूयते। अये, किं नु खलु मयि विज्ञापनव्यग्रे शब्द इव श्रूयते। सः एवं नटति, सः जानाति तत् किम् इति, तथापि अस्माकं कुतूहलम् अधिकं कर्तुं किमपि नेपथ्ये किमपि श्रूयते शब्दः, एवं करोति। सः नेपथ्याभिमुखम् एवं कृत्वा, अये किं नु खलु मयि विज्ञापनव्यग्रे, यदा अहं भवत्सु निवेदनां कर्तुम् आरब्धवान् तदा एव कोऽपि शब्दः, ध्वनिः श्रूयते। अनन्तरं सः एव वदति, अङ्ग पश्यामि। अङ्ग इत्युक्ते एतत् सर्वं नाटके भवति। अस्तु, पश्यामि किमिति, एतस्य कारणं किमिति पश्यामि इति। नेपथ्ये, फ्रम् बिहैण्ड् द कर्टन्, उत्सरतोत्सरतार्याः उत्सरत इति। उत्सरत इत्युक्ते मेक् वे, दूरं गच्छन्तु। अपसरत, मूव् वे, अर्घ्य हटिये, तथा हिन्दी भाषायां तथा भवति खलु, तादृश ध्वनिः श्रूयते, आदेशः। सूत्रधारः इदानीं वदति, भवतु विज्ञातम् इत्युक्ते, ओहो, कारणं ज्ञातम्। भृत्यैर्मगधराजस्य स्निग्धैः कन्यानुगामिभिः घृष्टमुत्सार्यते सर्वः तपोवनगतो जनः। सः इदानीं कारणं जानाति। अत्र उत्सरत इति अस्ति खलु, मूलग्रन्थे प्राकृतभाषायाम् अस्ति उत्सरः, उत्सरः इति तदा अस्ति, उत्सरः इति अस्ति। अत्र प्राकृतभाषया यदस्ति तद् न दर्शितं, सर्वं संस्कृतेन एव अस्ति। अत्र पुस्तकेषु, नाटकपुस्तकेषु प्राकृतभाषायां भवति। उक्तवती, तत्र भिन्नभिन्नजनाः आगच्छन्ति, लोको भिन्नरुचिः। केचन संस्कृतम् इच्छन्ति, केवलं केचन तत्र प्रान्तभाषा डैलेक्ट्स् यद् भवन्ति तदिच्छन्ति। सर्वेषां तत्र मनोरञ्जनं भवेत्। अतः पात्रेषु भिन्नभिन्नभाषायामपि प्रकाराः सन्ति। भवतु विज्ञातम्। अस्तु, ज्ञातं। भृत्यैर्मगधराजस्य स्निग्धैः कन्यानुगामिभिः घृष्टमुत्सार्यते सर्वः तपोवनगतो जनः। सः कारणं वदति, किं के एवम् उत्सारणकार्यं कुर्वन्ति इत्युक्ते, स्निग्धैः, अन्वयं प्रथमं पदच्छेदं करोमि। भृत्यैः, अत्र सन्धिः अस्ति, मगधराजस्य स्निग्धैः कन्यानुगामिभिः, कन्या अनुगामिभिः इति। घृष्टम् उत्सार्यते सर्वः तपोवनगतो जनः। अन्वयं वदामि। प्रायः अन्वय इति सर्वे जानन्ति। अन्वय इस् द style of arranging these letters, these words according to the meaning. कः उत्सार्यते, सर्वः जनः। कुत्र कुत्र, कैः, भृत्यैः। कस्य भृत्यैः? मगधराजस्य भृत्यैः। कीदृशैः भृत्यैः?
स्निग्धैः कन्यानुगामिभिः वृत्यैः। एवं यदा वयं प्रश्नं पृच्छामः श्लोकस्य सम्पूर्णार्थम् एकस्य अन्यपदेन सह सम्बन्धः, we are just arranging the words according to the meaning, that is called as अन्वय। अन्वय इत्युक्ते सम्बन्धः, क्रियापदेन सम्बन्धः, who, when, what, where, why एवं भवति। अस्तु, अत्र स्निग्धैः मगधराजस्य कन्यानुगामिभिः भृत्यैः तपोवनगतः सर्वः जनः घृष्टम् उत्सार्यते। पुनरेकवारं पठामि। स्निग्धैः मगधराजस्य कन्यानुगामिभिः भृत्यैः तपोवनगतः सर्वः जनः घृष्टम् उत्सार्यते। अत्र प्रथमम् आङ्ग्लभाषया वदामि। स्निग्धा इत्युक्ते अत्यन्त विश्वस्ताः, प्रीतिपात्राः, द लायल्। स्निग्धैः स्निग्धैः, all these are adjectives for the Bhrityas. How are they? People of the Tapovana are being moved away. So kaihi, by whom? स्निग्धैः मगधराजस्य कन्यानुगामिभिः भृत्यैः. So they are very loyal to the king, such bhattas. And whom are they following? Magadharajasya kanya anugamibhihi. They are following Magadharaja Kanya Padmavati and Bhrityaha. They are her guards. So by them, Tapovanagataha Sarvaha Janaha, the people of this ashrama, Grishtam, without any mercy or without any discrimination, nobody is spared. Utsaryate, they are warded, they are moved aside. इदानीम् अर्थं पश्यामः। स्निग्धैः इत्युक्ते आप्तैः अथवा विश्वस्तैः कन्यानुगामिभिः, मगधराजस्य कन्यानुगामिभिः। मगधराजा, मगधदेशस्य राजा यः अस्ति, इदानीं दर्शकस्य पिता, पद्मावत्याः पिता, तस्य नाम अत्र न भवति। मगधराजस्य कन्या इत्युक्ते पद्मावत्याः विशेषणं। कन्या अनुगामिभिः, तस्याः अनुचरैः तपोवनगतः सर्वः जनः, एकः अपि वृद्धादिजनाः, एकः अपि तत्र न अवशिष्टः, सर्वे जनाः घृष्टम् इत्युक्ते निश्शङ्कं, किमपि बालः वृद्धः इति किञ्चिदपि ते एवं न कुर्वन्ति। सर्वान् जनान् अपसरन्तु इति एवं कुर्वन्ति। तेषां किञ्चिदपि दया एव नास्ति इति एषः वदति। यतः ते कीदृशाः भृत्याः? अत्यन्तस्वामिनिष्ठाः, स्निग्धा, स्नेहपूर्णाः अथवा विश्वासपात्राणि, तादृश आप्ताः, तादृशभृत्यैः अपसार्यते इति सः कारणम् उत्सार्यते इति वदति। एवम् उक्त्वा सः निष्क्रमति। नौ द स्टेज इस् फर् द अदर् कैरेक्टर्स् टु एंटर्। स्थापना इत्युक्ते कथायाः मुख्यघट्टे सः एकम् एवम् उक्त्वा सः निर्गच्छति। पुनः भटानां प्रवेशः। उत्सरतोत्सरतार्याः उत्सरता इति पुनः ते पूर्वं नेपथ्ये आसीत्, इदानीं बहिः आगच्छन्ति, अग्रे आगच्छन्ति, रङ्गमञ्चे आगच्छन्ति। ततः प्रविशति परिव्राजकवेषो यौगन्धरायणः, आवन्तिकावेषधारिणी वासवदत्ता च। So now within the drama there is one more drama going to happen. यौगन्धरायणः तथा वासवदत्ता अन्यमेकं नाटकम् अभिनयं कर्तुम् इदानीम् अत्र प्रविष्टौ। यौगन्धरायणः अपि प्रविशति। तस्य पृष्ठतः वासवदत्ता, राज्ञी वासवदत्ता सामान्य अवन्ती राज्यस्य कन्या इव वेषं धृत्वा सा अपि आगच्छति। कर्णं दत्वा इत्युक्ते श्रुत्वा इति। कथम् इहापि उत्सार्यते? तस्य आश्चर्यं, यतः ते एकम् आश्रमं प्रविशतः।
योगन्धरायणः तथा वासवदत्ता। किं प्रायः नगरेषु एतादृशकार्यं दृष्टवन्तः वयम्। अत्र आश्रमे अपि एतादृश उच्चारणकार्य दे आर् मूविङ्ग् अवे पीपल्। एतत् प्रायः भवन्तः सम्यक् जानन्ति, बेङ्गलूरु तथा बृहत् नगरेषु यदा कोऽपि मुख्यमन्त्री वा कोऽपि राजकीयपुरुषः अथवा एवं प्रसिद्धव्यक्तिः यदा आगच्छति तदा मुख्यद्वारेषु सर्वत्र आरक्षकाः तिष्ठन्ति, सर्ववाहनानि अन्यत्र गच्छन्तु इति एवं निर्दिशन्ति, तद् भवति खलु। अतः नगरेषु तत् सामान्यम् अस्ति, किन्तु अत्रापि कथम् इह इत्युक्ते अत्र आश्रमे अपि उत्सार्यते, जनाः दूरीक्रियन्ते। कुतः? सः कारणं वदति। धीरस्याश्रम संश्रितस्य वसतस्तुष्टस्य वन्यैः फलैः मानार्हस्य जनस्य वल्कलवतस्त्रासः समुत्पाद्यते। उत्सिक्तो विनयादपेतपुरुषो भाग्यैश्चलैर्विस्मितः कोऽयं भो निभृतं तपोवनमिदं ग्रामीकरोत्याज्ञया। तस्य आश्चर्यं भवति। सः पृच्छति, धीरस्य आश्रमसंश्रितस्य वसतः तुष्टस्य वन्यैः फलैः मानार्हस्य जनस्य वल्कलवतः त्रासः, अत्रापि सन्धिः अस्ति, वल्कलवतः त्रासः समुत्पाद्यते। उत्सिक्तः विनयात् अपेतपुरुषः भाग्यैः चलैः विस्मितः कः अयं को निभृतं तपोवनम् इदं ग्रामीकरोति आज्ञया। इदानीम् अन्वयं वदामि। धीरस्य आश्रमसंश्रितस्य वसतः वन्यैः फलैः तुष्टस्य मानार्हस्य वल्कलवतः जनस्य त्रासः समुत्पाद्यते। When you arrange these words in order, बहु सुलभतया अर्थः ज्ञायते। इदानीं दर्शयामि कथम्। इदानीं सः किम् आश्रमे ये सन्ति तेषां विषये वदति। आश्रमजनाः कथं भवन्ति? ते धीराः भवन्ति, आश्रमेषु वसन्ति। अनन्तरं ते किं खादन्ति? वने यानि फलानि लभ्यन्ते तानि एव खादन्ति। खादित्वा तुष्टाः, ते सन्तुष्टाः। ओ अत्र एतद् नास्ति तन्नास्ति इति तेषां किमपि तथा चिन्ता नास्ति। ते अत्यन्तं सन्तृप्ताः, वन्यैः फलैः तुष्टाः। पुनः कीदृशाः? मानार्हजनाः, ते अत्यन्तं आदरणीयाः। ते किं धरन्ति? वल्कलवतः जनः। वल्कल इत्युक्ते द बार्क् आफ् द ट्री। यद् वने भवति तदेव ते धरन्ति। तादृशजनानां त्रासः समुत्पाद्यते, इस् कासिङ्ग् ट्रबल्। पुनः अत्र पश्यामः, धीराः। हौ आर् द धीरस्य? सर्वं people who are like this, people who are very very steady. They are not moved by the pleasure and pain. They are very knowledgeable persons. Ashrama samshritasya, they live in the hermitages. Vanyaihi phalaihi tushtasya, they are very content with whatever is available in the forest, and they are very happy. Manarha, they are very respectable. Manarhasya janasya, Manarhasya Valkalavatah janasya, they wear the bark of the tree. That means they live a very very simple life. For such people, trasaha samutpadite, they are creating trouble. Then saha chintayati, prayaha yaha evam karoti, prayaha saha atyanta garvitaha purushaha, उत्सिक्तः इत्युक्ते गर्वितः, विनयाद् अपेतपुरुषः, विनयहीनः पुरुषः। किमर्थं विनयहीनः? भाग्यैः चलैः,
भाग्य इत्युक्ते किं? सम्पत्, श्रीः, चलैः भाग्यैः. How is wealth? It's very, very fickle. So, maybe he's intoxicated by the sudden wealth that he has amassed or accumulated. Vismitah, atyanta garvitah. Kaha ayam bho? Who is this fellow? Who might be this fellow? Nibhratam tapovanam idam. A very peaceful tapovana. This idam tapovanam. Grami आज्ञया. तस्य आज्ञया, by his order. ग्रामीकरोति. ग्रामीकरोति इत्युक्ते अग्रामं ग्रामं करोति. This ashrama is not a grama इत्युक्ते अत्र नगरम् इति अर्थ. ग्रामः usually is a village. किन्तु अत्र कलुष दूषयति इति. He is polluting this serene or peaceful ashrama. पुनरेकवारं वदामि. धीरस्य, धीराः इत्युक्ते अत्यन्त गम्भीराः, जितेन्द्रियाः. धीरस्य अथवा स्थिरचित्तस्य, आश्रमसंश्रितस्य, आश्रमे वसतः, तुष्ट वन्यैः फलैः तुष्टस्य. तपोवने ते वसन्ति, तत्र वन्यफला. वन्य इत्युक्ते वने यानि फलानि भवन्ति, वन्यैः फलैः. वने यानि फलानि भवन्ति, अरण्ये तैः फलैः सन्तुष्टाः. मानार्हाः, ते अत्यन्त सम्माननार्हाः, सत्कारयोग्याः. वल्कलवतः जनस्य, ये तद्वल्कलं मूलफलानि खादित्वा तत्र यत् वल्कलमेव तरोः त्वक् द बार्क् आफ् द ट्री, तत् ये धरन्ति तादृशानां त्रासः, कष्टं समुत्पाद्यते, कष्टम् उत्पाद्यते. सः पृच्छति, भोः, भोः इत्युक्ते भटानुद्दिश्य, हे भटाः, उत्सिक्तः गर्वितः विनयात् अपेतपुरुषः. यः अत्यन्त ऐश्वर्यमदेन, तस्य नम्रता एव नास्ति. सर्वत्र सः गर्वम् एव प्रदर्शयति. किमर्थं? भाग्यैः चलैः विनयादपि विस्मितः विनयादपेतपुरुषः. सः किम् इदानीम् अत्यन्त सम्पत् अथवा श्रीः प्राप्तवान् अस्ति. तादृशः विनयात् अपेत इत्युक्ते हीनः पुरुषः. कः अयं? सः पृच्छति, हू इस् दिस् दट् इस् आर्डरिङ्ग् यू टु डू दिस्? एवं निभृतं तपोवनं, शान्तं, निभृतम् इत्युक्ते शान्तम्, इदं तपोवनम्, एतद् आश्रमं ग्रामीकरोति, आज्ञया ग्रामीकरोति, स्वस्य आदेशेन दूषयति. अत्र एतादृशं सुन्दरपरिसरमपि स्वस्य आज्ञया एवं सर्वान् उत्सरत इति एते भटाः निष्करुणाः सर्वान् दूरीकुर्वन्ति. प्रायः सः यः एवं आज्ञां करोति सः निश्चयेन विनयहीनः पुरुषः एव स्यात्. तस्य एते अत्यन्त स्वामिभक्ताः भृत्याः ते अपि अविवेकिनः जनान् एवं कुर्वन्ति इति योगन्धरायणः चिन्तयति. अत्र वासवदत्ता, आर्या, क एष उत्सारयति? किञ्चित् स्मरन्तु. वासवदत्ता सामान्य स्त्री इव वेषधारिणी, किन्तु सा का? सा वत्स राज्यस्य, वत्सदेशस्य महाराज्ञी, उदयनस्य अत्यन्तं प्रियपत्नी. योगन्धरायणः वदति, इदानीं राज्यं कष्टकाले अस्ति, अतः भवती यतः राजा त्वयि अत्यन्त प्रीतिमान् अस्ति, अनुरक्तः अस्ति, सः विलासप्रियः अस्ति, तस्मात् कारणात् अस्माकं राज्यं वैरिणः वशे अभवत्. अतः इदानीं किञ्चित् भवत्याः हस्ते एव अस्ति राज्यं. यदि भवती किञ्चित् एवम् अभिनयं त्यागं कर्तुं सिद्धा अस्ति, तदा वयं पुनः राज्यं पुनः सर्वं राज्यं प्राप्य वयं सुखेन भवामः. भवती अपि अनन्तरं
महाराज्ञी इव तत् सन्तोषं पुनः प्राप्नोति इति वदति योगन्धरायणः। एषा तादृशं त्यागं कृत्वा आगतवती। वयं बहुषु कथासु स्त्रीणां त्यागविषये श्रुतवन्तः। तुलसीदासस्य पत्नी वा न जाने, अनन्तरं कृष्णकर्णामृतविषयेपि तत्रापि यदा पुरुषाः अत्यन्त अनुरक्ताः भवन्ति तदा स्त्रियः तेषां तान् सन्मार्गे आनयन्ति। तत् अतीव व्यामोहः तत् न करणीयः इति ते पाठयन्ति। एवमेव वासवदत्ता अपि अत्र सामान्यस्त्रीवत् आगता अस्ति। तस्यापि बहु दुःखम्। इदमिदानीं सा प्रविष्टा अस्ति आश्रमं, लावाणकग्रामं त्यक्त्वा इदानीं मगधदेशप्रान्ते प्रविष्टा अस्ति। तत्क्षणमेव तत्र तस्याः स्वागतं त्यजतु, एवम् आगमनस्य आरम्भकाले एव एवम् उत्सरता इति यदा भवति तस्याः बहु खेदः, सा दुःखम् अनुभवति। आर्या, कः एषः उत्सारयति, क एषः? अत्र सर्वत्र सन्धयः सन्ति। कः एषः? ये अवगच्छन्ति, those who have learned sandhis, they can understand. Those who have not learned, no problem. काव्यानन्दं प्राप्नुवन्तु. काव्यानन्दः ब्रह्मानन्द सहोदरः. So it is no less than that Brahmananda that you get by doing penance or doing listening to music or whatever it is. So this is Kavyananda. So don't worry about grammatical peculiarities or nuances. कः एषः उत्सारयति? Who is this fellow? कः एषः अस्मान् दूरीकरोति? तदा योगन्धरायणः वदति, भवति यो धर्माद् आत्मानम् उत्सारयति। एषः कीदृशः पुरुषः? यः धर्मात् आत्मानम् उत्सारयति, यः धर्मं न आचरति, स्वयं धर्मं यः न आचरति, धर्मात् आत्मानम् उत्सारयति, one who is not who does not follow dharma, that means कोऽपि अधर्मी इति वदति। तदा वासवदत्ता वदति, तस्य दुःखमेव भिन्नम्। एषः योगन्धरायणः किं वदति? भृत्याः दुष्टाः विवेकिनः, राजा विनयहीनः पुरुषः, तस्य चिन्तनं तथा अस्ति। किन्तु वासवदत्तायाः मनसि, आर्या, न ह्येवं वक्तुकामा, अहमपि नाम उत्सारयितव्या भवामि इति सा वदति। आर्या इत्युक्ते पूज्या, न हि एवं वक्तुकामा, मम उद्देशः सः न वक्तुकामा। I did not mean that. अहमपि नाम इत्युक्ते किं? तत्र emphasize on that. अहमपि नाम even me नाम उत्सारयितव्या भवामि इति। अहं पूर्वं का आसम्? महाराज्ञी। तादृशी अहमपि अत्र सामान्यापि न, सामान्यानामपि तथा न भवति। गच्छतु, दूरीकरोतु, दूरं गच्छतु इति यदा भवति तत् किमपि बहु गौरवं विना वचनं खलु। अतः तस्याः बहु महत् दुःखं भवति। अहमपि नाम उत्सारयितव्या भवामि इति तस्याः चिन्ता। योगन्धरायणः तदा वदति, सान्त्वनं वदति, भवती एवम् अनिर्ज्ञातानि दैवतानि अवधूयन्ते। पुनः एकवारं तथैव पठामि, अनन्तरं सन्धिविच्छेदं करोमि। भवती सम्बोधनं तस्याः, हे राज्ञी, एवम् अनिर्ज्ञातानि दैवतानि अवधूयन्ते। एवम् ईदृशविधेन अनिर्ज्ञातानि, येषां परिचयः नास्ति, दैवतानि अवधूयन्ते। यदि देवताः एवं वेषधारिणः आगच्छन्ति, एते भटाः ते देवताः इति न ज्ञात्वा तानपि दूरीकुर्वन्ति। अतः किं भवत्याः विषये किं तथा दुःखम् अनुभवति? यदि देवः साक्षात् भगवान् अत्र आगच्छति चेत्, अन्य वेषान्तरेण आगच्छति चेत्, सः अपि दूरीक्रियते।
पुनः वासवदत्ता वदति, आर्या तथा परिश्रमः परिखेदं नोत्पादयति यथा अयं परिभवः। स अस्मिन् नाटके सम्पूर्णतया 6 अङ्केषु वासवदत्तायाः अत्यन्तभासः किं, तस्याः मनसि याः भावनाः भवन्ति तत्सर्वं अत्यन्त तत् सूक्ष्म. हि स्टडीड द माइंड्स, इज अ ग्रेट फिलासफर. अत्र एषा महाराज्ञी सा वदति, तथा परिश्रमः परिखेदं न उत्पादयति यथा अयं परिभवः. सा वदति, सा प्रायः पादाभ्याम् आगतवती एतावत् पर्यन्तं. परिश्रम इस् टयर्ड्नेस्. परिखेदं न उत्पादयति, तस्याः अभिप्रायः कः, अहं भवता सह पादाभ्याम् एतावत् दूरम् अत्यन्त कठिनमार्गे आगतवती, तथापि तद् कष्टमिति न चिन्तयामि यथा अयं परिभवः. एषः यथा परिभवः इत्युक्ते मम किञ्चित् अनादरः अत्र यथा भवति तत् मया मार्गश्रमः अपि अत्यन्त अधिकः न, किन्तु एवं यथा मम अनादरः भवति तद् अतीव दुःखकरम् इति वदति. भुक्तोञ्जित एष विषयो अत्र भवत्या. सः वदति, किमर्थं तथा चिन्तयति? भुक्त उञ्झित एष विषयः अत्र भवत्या. अत्र भवति इत्युक्ते नाटकेषु यदा समारंभे मुख्य अतिथि तदा किं हिंदी भाषायां आप महान गायक है, आप महान कवि है, प्रसिद्ध कवि है, एवं भवति खलु. अत्र भवति इति स्त्रीलिङ्गे भवति, अत्र भवान् इति पुल्लिङ्गे भवति. सः स्मारयति, किञ्चित् भवत्याः पूर्वतन जीवनं स्मरतु. भुक्तोञ्जित एष विषयः अत्र भवत्या, नात्र चिन्ता कार्या. अत्र किम् अस्ति, भवती पूर्वम् एतद् अनुभूतं. भुक्त उञ्झित. भुक्त मीन्स् यु हाव् एन्जाय्ड एंड लेफ्ट. भवती अपि राज्ञी आसीत्, अतः दिस् यु हाव् ऑलरेडी एन्जाय्ड. दिस् इस् अ पास्ट एक्सपीरियन्स फॉर यू. न अत्र चिन्ता कार्या. चिन्ता न करोतु. कुतः? बिकास् पूर्वं त्वयाप्यभिमतं गतमेवमासीत्, श्लाघ्यं गमिष्यसि पुनर्विजयेन भर्तुः. कालक्रमेण जगतः परिवर्तमाना चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः. पूर्वं त्वया अपि अभिमतं गतम् एवम् आसीत्. पूर्वतन किञ्चित् एकक्षणं किञ्चित् तत्र अत्र एतत् पद्यं शार्दूलविक्रीडित छन्दसि. जस्ट फॉर युवर इन्फॉर्मेशन, शार्दूलविक्रीडितम् इति छन्दः. छन्द इस् द स्टैल ऑफ राइटिंग पोएट्री. दिस टाइप ऑफ पोएम इस् कॉल्ड शार्दूलविक्रीडितम्. यत्र 19 अक्षराणि भवन्ति. तस्य पठनक्रमः अत्र केवलम् अत्र इति न. whenever you are reading a शार्दूलविक्रीडित छन्दस्, the way of splitting is 12 plus 17. धीरस्याश्रम संश्रितस्य वसतः. If you want to split, you cannot take pause elsewhere. There is a rule. So that has been beautifully given in the Lakshana of that Chandas. Surya Ashva. He says with a code word. Surya means 12, Dvadasha Adityaha, and Ashva is 7, his 7 horses. So 12 plus 7, how do you divide that? How do you divide 19? It is 12 and 7. If you want to take a pause for breath, it is 12 and 7. Remember, whenever you are reading a Shardula Vikridita Chandas, you can take a pause after the 12th letter and then again 7. धीरस्याश्रम संश्रितस्य वसतः तुष्टस्य वन्यैः फलैः मानार्हस्य जनस्य वल्कलवतः. Again here you can this Yakundendu Tusharahara Davala, all these are in this chandas.
You can now, as you know, you can count the number of letters. Whenever it is 19, you can do that, apply that. Astu, atra pashyamah. Atra pashyantu. पूर्वं त्वया अपि अभिमतं गतम् एवम् आसीत् श्लाघ्यं गमिष्यसि पुनः विजयेन भर्तुः कालक्रमेण जगतः परिवर्तमाना चक्रारपङ्क्तिः इव गच्छति भाग्यपङ्क्तिः. This line has been very famous. This is used as a saying. उक्ति चक्रारपङ्क्तिः इव गच्छति भाग्यपङ्क्तिः. पूर्वम् अन्वयं वदामि. पूर्वं त्वया अपि एवं गतम् अभिमतम् आसीत्. पूर्वं त्वया एवं गतम् अभिमतम् आसीत्. पुनः अत्र पुनः भर्तुः विजयेन श्लाघ्यं गमिष्यसि. कालक्रमेण परिवर्तमाना जगतः भाग्यपङ्क्तिः चक्रारपङ्क्तिः इव गच्छति. सः योगन्धरायणः तस्याः सान्त्वनं करोति. This bhagya, this fate, it keeps changing. Our fortune, bhagya panktihi ityukte fortune api bhavati. Sah vadati पूर्वं त्वया अपि एवं अभिमतं गतम् आसीत्. Earlier, you too have enjoyed this state, that being a queen, and while you were a queen, you might have done this naturally, as a queen is walking on the streets or coming out of the palace. Naturally, guards will make the people move away from the main path. Ataha purvam tvayapi gatam evam abhimatam asit. Anantaram punaha bhartuho vijayena. When your husband gets back the kingdom, shlagham gamishyasi. You can enjoy enjoy all the comforts that you are doing earlier. Kalakramena parivartamana jagataha. This world is continuously changing. This bhagya and everything is changing. Why talk about fortune? Bhagya panktihi, chakrara panktihi vagachati. Like the spokes of a wheel that keeps moving up and down. Idanim asyam sthitau asti bhavati. Punaha yada punaha bharta राज्यभारं राज्यलक्ष्मीं प्राप्नोति पुनः भवति महाराज्ञी भविष्यति. अत्र पुनरेकवारं संस्कृतभाषया वदामि. पूर्वम् इत्युक्ते यदा भवती वत्सदेशे महाराज्ञी आसीत्, त्वया अपि त्वमपि एतद् अनुभूतवती. त्वया अपि गतम् एवं अभिमतम् आसीत्. अभिमतम् इत्युक्ते तत् सम्मतम् आसीत्. यदा भवती महाराज्ञी आसीत् तदा यदा भटाः भवत्याः सम्माननार्थं जनान् दूरीकुर्वन्ति स्म, भवती तत् सर्वम् अङ्गीकृतवती. मास्तु मास्तु तथा न कुर्वन्तु इति उक्तवती वा? न, अभिमतमेव आसीत्. अतः अनन्तरं किम् एतादृशी स्थितिः शाश्वतं वा? न. भर्तुः पुनः विजयेन, यदा तव भर्ता उदयनः विजयं प्राप्नोति, राज्यलक्ष्मीं प्राप्नोति, तदा श्लाघ्यं पुनः गमिष्यसि. श्लाघ्यम् इत्युक्ते पुनः जनानां प्रीतिपात्रं भविष्यति भवति, अथवा पुनः सर्वं गौरवसम्माननं प्राप्नोति. जगतः कालक्रमेण परिवर्तमाना जगतः. जगत् कथम् अस्ति? एषः लोकः, संसारः अथवा प्रपञ्चः कालक्रमेण सर्वं परिवर्तनशीलम् अस्ति. एव्रिथिङ्ग् कीप्स् चेञ्जिङ्ग् हियर्.
नथिंग इज परमानेंट एवं यदा तथा अस्ति भाग्यपङ्क्तिः भाग्य पङ्क्तिः इत्युक्ते द सीरीस् अत्र भाग्यपङ्क्तिः विजय श्रीः अपि चक्रारपङ्क्तिः इव यथा चक्रस्य अरः इस् द स्पोक्स् आफ् द व्हील् तथा कालक्रमेण अथवा समयानुगुणं यदा जगत् परिवर्तनशीला अस्ति कथमस्ति चक्रस्य अरपङ्क्तिः इव एकवारम् उपरि गच्छति पुनः अनन्तरम् अधः गच्छति इदानीं प्रायः भवत्याः स्थितिः एतादृशी अस्ति सामान्यस्त्री इव अस्ति अतः चिन्तां न करोतु पुनः यदा भर्ता राज्यं प्राप्नोति पुनः भवती सर्वं सुखम् अनुभवति पूर्वं त्वयाप्यभिमतं गतमेवमासीत् श्लाघ्यं गमिष्यसि पुनर्विजयेन भर्तुः कालक्रमेण जगतः परिवर्तमाना चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः अत्र वसन्ततिलक इति छन्दः केवलं नाम श्रुत्वा स्मरन्तु ये अधिकं ये पूर्वमेव छन्दः सर्वं पठितवन्तः ते तत्र छन्दो विभागं तत्र सर्वं कृत्वा गणं कृत्वा ते आनन्दम् अनुभवन्तु येषां छन्दोपरिचयः नास्ति केवलं शार्दूलविक्रीडितं यु विल् बि मोर् सी knowledge is like an asset you are learning something that makes you happier आनन्द स एव ज्ञानानन्द इति ज्ञानस्य किमपि मीटर् अस्ति वा ओ अहम् एवं ज्ञानं प्राप्तवती अधिकम् अस्ति उपरि तद् गच्छति मीटर् एवं दर्शयति नीडल् इति नास्ति यदा सर्वाणि पदानि सर्वेषां पदानां पदपरिचयः भवति तदा मनसि ओ एवम् अहम् एतत् सर्वं जानामि इति सन्तोषः आनन्दः भवति काव्यस्य आनन्दः अनन्तरम् अत्र छन्दसः वसन्ततिलक इति छन्दः तत्र 14 अक्षराणि तत्र सुप्रभाते पद्यानां वसन्ततिलक छन्दसि सन्ति यत्र पुनः भवन्तः एतादृश श्लोकं शृण्वन्ति किञ्चित् तत्र अप्लै कुर्वन्तु कुत्र किञ्चित् गणनां कुर्वन्तु 1 2 3 4 यू कैन काउंट द नंबर ऑफ लेटर्स व्हेन यू हियर somewhere that पूर्वं त्वयाप्यभिमतं गतमेवमासीत् that same सुप्रभात tune can be applied to this श्लाघ्यं गमिष्यसि पुनर्विजयेन भर्तुः कालक्रमेण जगतः परिवर्तमाना चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः यदि इच्छन्ति तथा पठन्तु तदा ज्ञायते ओहो वसन्ततिलक इत्युक्ते एवमस्ति किञ्चित् ज्ञानवर्धनं भवति तत्र नाटकस्य अग्रे पश्यामः पुनः वटाः प्रायः अत्र चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्ति is a very famous saying of Bhasa that even to this day it can be applied उत्सरतार्याः उत्सरता पुनः भटानां कार्यं किं ते एतेषां मनसि किम् अस्ति इति ते चिन्तयन्ति वा न तेषां स्वामी आदेशं ते अक्षरशः पालयन्ति अतः उत्सरतार्याः उत्सरता तदा ततः प्रविशति काञ्चुकीयः काञ्चुकीयः इत्युक्ते अत्र कुत्रचित् नाटकेषु कञ्चुकीयः इति अस्ति कञ्चुक इस् अ लाङ्ग् कोट् person who wears that usually he guards the antahpura stri antahpura he will have a long silver this thing what is it called yashti स्मृतवती अस्तु कञ्चुकीयः अत्र काञ्चुकीयः इति अस्ति सः वृद्धः ब्राह्मणः भवति सामान्यतया अत्यन्तज्ञानी अपि भवति स रक्षकः अङ्गरक्षकः अपि सः प्रविशति एकस्य भटस्य नाम प्रायः सम्भशक इति सम्भशक न खलु उत्सारणा कार्या न खलु अत्र सन्धिः अस्ति न खलु उत्सारणा कार्या एवं न कर्तव्यं किं करोति एतादृशकार्यम् एषः आश्रमप्रदेशः न खलु नेवर् नेवर् एवं न कुर्वन्तु इति सः वारयति पश्य
परिहरतु भवान् नृपापवादं न परुषमाश्रमवासिषु प्रयोज्यं नगरपरिभवान् विमोक्तुमेते वनमभिगम्य मनस्विनो वसन्ति। परिहरतु भवान् नृप अपवादं न परुषम् आश्रमवासिषु प्रयोज्यं नगरपरिभवान् विमोक्तुम् एते वनम् अभिगम्य मनस्विनः वसन्ति। सः किमर्थं न करणीयमिति वदति। इदानीं किं भवति, योगन्धरायणः अथवा अन्ये सर्वे महाराजस्य विषये कीदृशः एषः दुष्टः राजा, सर्वान् तपस्वी जनान् अपि एवं दूरीकरोति इति चिन्तयन्ति। महाराजस्य एव विषये जनाः एवं दुष्टः इति चिन्तयन्ति। अतः काञ्चुकीयः तान् वारयति। परिहरतु भवान् नृपापवादं, भवान् नृपापवादं परिहरतु। आश्रमवासिषु, अत्र अस्ति खलु परुषम् आश्रमवासिषु इति, आश्रमवासिषु परुषं न प्रयोज्यम्। एते मनस्विनः नगरपरिभवान् विमोक्तुं वनम् अभिगम्य वसन्ति। सः वदति, bring not the name of the king in like disrespect. यतः you are parusha इत्युक्ते harsh, you are behaving in a very, you are dealing with these people in a very harsh way. And how are these people? They have moved from nagaras, from busy places to this peaceful ashrama, and they are people who are to be respected. Such people are treating in a very bad way by you, and by doing this, what will happen? The king will get a bad name. अतः मास्तु इति। परिहरतु भवान् नृपापवादम्। भवान् इत्युक्ते तान् भटम् उद्दिश्य, सम्भाषकम् उद्दिश्य वदति, भवान् नृपस्य अपवादं परिहरतु। नृपस्य, महाराजस्य इदानीं दूरीकरणेन यः अपवादः भवति तत् परिहरतु। परिहरतु इत्युक्ते इदानीं स्थगयतु, एतादृशं कार्यं न कुर्वन्तु। यतः आश्रमवासिषु, एतादृश तपस्विषु ये आश्रमे वसन्ति, परुषम् इत्युक्ते कठोरं, दयारहितं न प्रयोज्यम्, एतादृशकार्यं न करणीयम्। एवं दण्डं सर्वं गृहीत्वा गच्छन्तु गच्छन्तु इति तथा न करणीयम्। अनन्तरम् एते कीदृशाः जनाः? मनस्विनः, तेषां मान एव धनम्, अत्यन्तगौरवार्हाः एते तपस्विनः नगरपरिभवान् विमोक्तुम्। नगरे किं भवति? नगरे तेषाम् अपमाननं भवति अथवा अशान्तिः भवति, तत्सर्वं विमोक्तुं ते किं तद् न इच्छन्ति, तत्सर्वं त्यक्त्वा वनम् अभिगम्य वसन्ति। एतादृश शान्तपरिसरम् इच्छन्तः अत्र आगत्य वसन्ति। अत्रापि आगत्य महाराजस्य आज्ञा इति तथा न कुर्वन्तु इति सः तान् वारयति, भटान् वारयति। अत्र पुष्पिताग्र इति छन्दः। अस्तु, अत्र स्थगयामि। अपेता इत्युक्ते वित् दाट्, विनयाद् रहित इति। अपेत हीनाः, विनयात् अपेत पुरुषाः। उत्सारयति इस् मूविङ्ग् अवे, दूरीकरोति। उत्सारणकार्य इत्युक्ते हटाना इति हिन्दी भाषायां भवति खलु, तथा। PDF विषये शीघ्रमेव तद् क्रियते, चिन्तां न कुर्वन्तु। कोऽपि हस्तं नयति चेत्, अस्ति चेत् अहं, कोऽपि अस्ति वा किमपि प्रश्नः? सौम्या इति अस्ति, अस्तु पृच्छतु भगिनी। अहं have allowed you to talk. अस्तु, क्षम्यताम्।
सौम्या वदतु। परिहरतु भवान् तस्य तस्य श्लोकस्य छन्दः किम् आचार्य पुनरपि कृपया वदतु। पुष्पिताग्र इति, पुष्पिताग्र इति। अस्तु, धन्यवादः। नमस्ते भगिनी। नमस्ते, कृत्तिका वदामि। वदतु। PDF मध्ये प्रतिश्लोकस्य अन्वयम् अस्ति खलु? नास्ति इति मन्ये भगिनि। केवलं पाठ्यं दीयते, अन्वयः प्रतिपदस्य अर्थः तदर्थमेव एषा कार्यशाला अस्ति। अतः अत्र शृण्वन्तु, अनन्तरं पाठ्यं पुनरेकवारं। मम प्रार्थना अथवा आशयः एवमेव अस्ति, यदा अत्र वेबिनार् आगच्छन्ति, अत्र फलकमध्ये स्क्रीन् मध्ये सर्वं दृश्यते खलु? सावधानेन शृण्वन्तु. And then I think there are many Swapna Vasavadatta's many versions are available in the internet. That you can get photocopied. If you want, you can refer it later. Or what you can, one more suggestion is, यद् अन्वयम् अहं वदामि तत्र मनसि श्रुत्वा भवन्तः पुनरेकवारं पद्यं दृष्ट्वा भवन्तः स्वयं कर्तुं प्रयत्नं कुर्वन्तु. That will be an added advantage. पुनः यदि कुत्रचित् संशयः अस्ति, पुनरेकवारम् अत्र श्रोतुं शक्नुवन्ति, रेकार्डिङ्ग् तत् सर्वं भवति। एतेन किं भवति, युष्माकं ज्ञानं वर्धति। अस्तु भगिनि, अस्तु, धन्यवादः। I'll go to the next one. Purnima. Namo Namaha Mohoday. Namo Namaha. Some sentences are written in black color and some sentences are written in another color. So is there a reason for it? Yes. I'll padyam. Okay. Tad idanim share screen स्थगितवती. किञ्चित् पश्यामि. For example, Yogandharayan's sentences were there. No, it's not a rule, Bhagini. Just to show that variation, if it is a poem or if it is a Stri Patra, tatha tavadeva, tatra niyamah kimapi tata nasti. Nothing like that. So, if it is Padya, then it is written in color other than black. It is just an indication to make ourselves that demarcation. That's all. It's not a rule at all. That color and all. Okay. Dhanyawad. Anantaram Dr. Vijaya. Namaste. मम आशा किम् अस्ति चेत् अत्र यत्र यत्र भवत्याः वर्धक चलन्ति तत् समये किञ्चित् तत्र एकं वा द्वि पङ्क्तिं स्वीकृत्य अत्र संक्षिप्तरूपेण किम् अभवत् इति एकवारं वक्तुं शक्यते वा? किं भगिनि पुनरेकवारं वदतु। इतोपर्यन्तं किम् अभवत् वासवदत्ता विषये, अनन्तरम् उदयन विषये, अनन्तरं किम् अभवत् एतपर्यन्तं संक्षिप्तरूपेण आरम्भसमये अग्रिमकथा वा अग्रे किं भविष्यति इति वा? इतोपर्यन्तं किम् अभवत् इति, इतः पूर्वं किम् अभवत् इति तद्दिने द्वितीयकक्षायाम् उक्तवती खलु कथा। तदेव न आसीत् वा? प्रति वर्गे अत्र किञ्चित् संक्षिप्तरूपेण वक्तुं शक्यते वा इति आरम्भे उक्तवती खलु। योगन्धरायणः अनन्तरं वासवदत्ता सामान्य वेषान्तरं कृत्वा इदानीम् आगच्छतः आश्रमं, सः पुनः राज्यं पुनः प्राप्तुम् इच्छति, तत्सर्वम् उक्तवती खलु अद्य। अस्तु। यतः तदेव पूर्वतनकथामेव पुनः वदामि चेत् तद् बहु दीर्घा भवति, अनन्तरं बहूनां अतः। अस्तु वा, किञ्चित् वदामि, चिन्ता मास्तु। बालकृष्ण महोदय, अत्र एक नामः अस्ति योगन्धरायणः इति
युगन्धर इत्युक्ते the one who bears that yoke in a cart, that main this thing who bears the burden. युगन्धरः इति शिवस्यापि नाम अस्ति इति कुत्रचित् श्रुतं मया. प्रायः योगन्धरायणः इति सम्बन्धी शिवसम्बन्धी इति. वासवदत्तायाः नाम सा तस्य पिता चण्डमहासेनः प्रद्योतः इति इन्द्रस्य प्रभावेण, वासवः इत्युक्ते इन्द्रः, तस्य प्रसादात् एषा पुत्री प्राप्ता इति, अतः वासवदत्ता इति. सर्वेषु किमपि चमत्कारः भवेत् इति न, किन्तु अस्ति, अर्थः तु अस्ति तावदेव. रायण तथा रायण्ण कन्नड भाषाया एकः नाम रायण्ण अस्ति. किमपि सम्बन्धमस्ति वा तत्सम तद्वा वा? रायण्ण इत्युक्ते अण्ण इति तद् रायण्ण भवति. अत्र किं बादरायण, यौगन्धरायण तथा रायण्ण, तत्र द्वित्वं नास्ति, नकारः द्विवारं नास्ति. रायणः तत्सम तद्भव न किमपि न तथा. अस्तु, एक प्रश्न अपि अहं पृच्छामः क्वेश्चन् आन्सर् चाट् मध्ये, कृपया. किमिति, किं पृष्टवान्? अभिमत एतस्य पदस्य विरुद्धपदं किं महोदय? अनभिमतं, न अभिमतम् इति, अनभिमतम् इति भवति. अगेन्स्ट्. अभिमतम् इत्युक्ते सम्मतम् इति अस्ति. असम्मतम् अनभिमतम्. मैथिली. धन्यवादः. नमस्ते मैथिली अस्ति वा? श्रूयते. भगिनी, अद्यतनपाठे सर्वं संस्कृतभाषायामेव अस्ति. सत्यं, पाठ्ये प्राकृतभाषया न दर्शितमस्ति. तन्नास्ति भगिनि. अहं यदि आवश्यकं यस्य पात्रस्य प्राकृतम् इति वदामि. अस्तु. यत्र वासवदत्ता वदति तत्रापि प्राकृतमेव अस्ति. अस्तु. प्रायः अत्र अस्मिन् नाटके शौरसेनी इति तादृश प्राकृतस्य सा शैली अस्ति. अस्तु भगिनि, धन्यवादः. विशाली वा? विशाली, वैशाली वा? नमस्ते महोदय. नमस्ते. श्रूयते. I just want to check about the Sandhi and Samasa. So Sandhi, usually I split whenever I read the sentences. I split the Sandhis. I'm not naming the Sandhis. So we need to find out ourselves. Yes, Bhagini. Yadi bhavati Sanskritam patitavati asti. No, Sandhi is okay, but Samasa is a bit difficult because it's based on the context, right? Yes. If you have learned Samasa, then without any, with ease you can do it. But still not very. No, what I can say, I'm not comfortable with नाटकस्य किं भवति, यदा नाटकं, when you take it for the detailed study, word by word, how you get it, तस्य पदस्य निष्पत्तिः, यदा तत्सर्वं कुर्मः, that then each नाटका will go for 1 year or 1.5 years like that. बहु दीर्घं भवति. एकैकस्य पदस्य निष्पत्तिः, समासः, तत्सर्वम् अत्र न कुर्मः. यत्र यद् आवश्यकं तद् वदामि. But do we have any, Mahodaya? Do we have any material we can refer? PDF इंटरनेट् मध्ये वासवदत्ता नाटकं लभ्यते खलु, तत्र अस्ति, तत् कर्तुं शक्नोति. माधवन्. Thank you. माधवन् इति अस्ति वा? नमस्कारः महोदय. नमस्ते. माधवी, क्षम्यतां, माधवी. चिन्ता नास्ति. तत्र सूत्रधारः भवतु विज्ञातम् इति
उक्त्वा अनन्तरं भृत्यैः मगधराजस्य स्निग्धैः हा इति सः वदति किं करोति फस्ट् सः आश्चर्यं प्रदर्शयति कः एषः शब्दः इति अनन्तरं सः एव ओहो एवं स्यात् इति सः कारणं वदति भवतु विज्ञातम् ओ ज्ञातं मया इत्युक्ते तदपि नाटकस्य एकः भागः he wants to make known the fact that it is by those first he will he will enact as if he is unaware of that sound then he says oh yes I came to know tata तत्र घृष्टम् इति एकं पदं प्रयुक्तः अस्ति तस्य विषये अपि मम दृष्टम् सन्देहः इत्युक्ते तत्र निर्लज्जा इति भवति निश्शङ्कं that without merciless or without any feeling तथा अर्थाः भवन्ति अस्तु अस्तु धन्यवादाः कः अस्ति सर्वेषां कोऽपि अस्ति वा शङ्करी भगिन्याः अभवत् खलु भगिनी अभवत् खलु न महोदय नमस्ते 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 महोदय युगन्धरा इति अम्बायाः नाम ललितासहस्रनामस्तोत्रे विद्यते युगन्धरा इति योगानन्दा युगन्धरा इति भवति युगं नाम युगलम् अथवा द्वयम् इति भवति किल तादृश अर्थः युग्म इत्यपि युग्म एवमपि अथवा चत्वारि युगानि इत्यपि युगानि धरति इति एकः अर्थः एवं शकटयानं भवति किल शकटं भवति तस्य योक् इति तद् द्वौ अपि तेन एव धरति इति कारणेन युगन्धरा यः भारं धर्तुं समर्थः अम्बा एवं जगत् सर्वं धरति इति कारणेन युगन्धरा इति अर्थः इति पुल्लिङ्गे युगन्धरः भवति युगन्धरः सम्बन्धी युगन्धरायण पुनः महोदय प्रथमश्लोकः पद्मावतीर्ण तत्र मम अवगमनं नास्ति तत्र शब्दालङ्कारे अर्थालङ्कारस्य अपेक्षया शब्दालङ्कारे एव चमत्कारः पद्म अवतीर्ण इत्युक्ते अवतारः कमलम् इव अवतीर्णः पूर्णः तत्र कमलस्य यथा कोमलता अस्ति तथा एतस्य भुजौ स्तः इति ओ सुन्दरमस्ति पद्मावती इति नाम अपि तत्र भवति पद्मावतीर्णा कथापात्राणां सूत्रधारः बलदेवः विष्णोः अंशावतारः सः तत्र तस्य भक्तिः केचन तथा अनन्तरं केचन वदन्ति एतद् भासस्य पद्यं न इत्यपि केचन वदन्ति पुनः केचन अत्र स्वारस्यं कुत्र अस्ति इति स्वारस्यम् अस्ति एव नाटकानां प्रमुखपात्राणाम् उल्लेखः अस्ति स्वारस्यम् अस्ति किन्तु अर्थः बलरामस्य भुजौ इत्युक्ते पुनः तत्र सङ्केतार्थः इत्युक्ते प्रायः योगन्धरायण रुमण्वान् भुजौ बलस्य भुजौ इव ते तयोः तौ मन्त्रिणौ एवं सर्वम् अन्य अर्थं वयम् एवमेव चिन्तयित्वा एवमपि भवति इति वक्तुं शक्नुमः तदेव इति निश्चयेन न किन्तु तत्र चमत्कारः मुद्रालङ्कारे एव चक्रारपङ्क्ति सम्यक् अस्ति सत्यं धन्यवादः अस्तु महोदय कोऽपि अन्यः कोऽपि अस्ति वा प्रायः समाप्तं सर्वेषाम् अस्तु समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः परश्वः बुधवासरे 6:30 पुनर्मिलामः।